ఈ ఛానల్ను సబ్స్క్రైబ్ చేసుకోవడానికి సబ్స్క్రైబ్ బటన్ ప్రెస్ చేయండి. పక్కనున్న బెల్ ఐకాన్ను క్లిక్ చేయండి. महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्यः सर्वस्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानन्तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायं चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवतः तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदं मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिताम् तवैश्वर्यै यत्तज्जगदुदय रक्षाप्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं व्याक्रोशीं विदधत इहैके जडधियः किमिह किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्वर्ये त्वयि अनवसरदुस्थो हतधियः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यै योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यादृजुकुटिलनानापथजुषां नृणामेको गम्यस्त्वमसि पयसामर्णव इव महोक्षखट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेतीयत्तव वरदतन्त्रोपकरणं सुरास्तां तां रिद्धिं दधति तु भवद्भ्रूप्रणिहितां न हि स्मात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुव्ये
जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथमतैर्विस्मित इव स्तुवञ्जीर्हेमि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यै यत्नाद्यदुपरि विरिञ्चिर्हरिरध परिच्छेत्त्वय्याता वनलमनलस्कन्धवपुष ततो भक्तिश्रद्धा भरगुरुगृणद्भ्याङ्गिरिशयत् स्वयन्तस्थिताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरव्यतिकरम् दशास्यो यद्बाहो न भृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहवले स्थिरायास्त्वद्भक्तेस्त्रिपुरहरविस्फुर्जितमिदम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयत अलभ्यापातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासेद् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्रां नो वरद परमोच्चैरपि सतीम् अधश्चक्रेवाणः परिजनविधेय त्रिभुवन न तच्चित्रं तस्मिन् वरिवसितरे त्वच्चरणयो न कस्या उन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविशंसंहृतवतः सकल्माषकण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखा स पश्यन्नीश त्वाम् इतरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभव महीपादाघातात् व्रजति सहसा संशयपदम् पदं विष्णुर्भ्राम्यद्भुजपरिघरुघ्नग्रहगणम् मुहुर्द्यौर्द्यौ स्थैयात्यनिभृतजटाताडिततटा जगद्रक्षायै त्वं तटसि ननु वामैव विभूता वियद्व्यापीतारागणगुणितफेनोद्गमरुचि प्रवाहो वाराय पृषतलघुदृष्टशिरसि ते जगद्वीपाकारं जलधिवलयं तेन कृतमित्यनेनैवोन्नेयं धृतमहिमदिव्यं तव वपुः रथक्षौनीयन्ता शतधृतिरगेन्द्रो धनुरथो
रथाङ्गे चन्द्रार्कौ रथचरणपाणिशर इति दिधक्षोस्ते कोऽयं त्रिपुरतृणमाणम्बरविधि विधेयैक्रीरन्तो न खलु परतन्त्रा प्रभुधियः हरिस्ते साहस्रं कमलवलिमाधाय पदयो यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलं गतो भक्त्युद्रेक परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवम् श्रुतौ श्रद्धां वद्ध्वा दृढपरिकरः कर्मसुजनः क्रियादक्षो दक्ष क्रतुपतिरधीशस्तनुभृतां ऋषीणामार्त्विज्यं शरणदसदस्यासुरगणा क्रतुभ्रंशस्त्वत्त क्रतुफलविधानव्यसनिनो ध्रुवं कर्तु श्रद्धा विधुरमभिचाराय हिमखा प्रजानाथन्नाथ प्रसभमभिकं स्वान्दुहितरं गतं रोहिद्भूतां ऋरमयिषु मृष्यस्य वपुषा धनुष्पाणेर्यातं दिवमपि सपत्राकृतममुं त्रसन्तन्तेऽद्यापि त्यजति न मृगव्याधरभस स्वलावण्याशंसाधृतधनुषमन्नाय तृणवत् पुरःप्लुष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैनन्देवी यमनिरतदेहार्धघटनाद् अवैति त्वामद्धा वतवरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाचा सहचरा चिताभस्मालेप स्रगपि नृकरोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमवधायात्तमरुतः प्रहृष्य द्रोमाण प्रमदसलिलोत्सङ्गितदृश यदालोक्याह्लादं हृदयिव निमज्यामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्त्वं वयमिह तु यत्त्वन्न भवसि त्रयीन्तिस्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरान् अकाराद्यैवर्णैस्तिभिरभिदधत्तेर्न विकृति तुरीयन्ते धाम ध्वनिभिरवरुन्धानमणुभिः
समस्तं व्यस्त्वं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्र पशुपतिरथोग्रसः महांस्तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदविष्ठाय च नमो नमक्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेत क्लेशवश्यं क्वचेदं क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धि इति चकितममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारन्न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठ पुष्पदन्ताभिधानो रुचिरमलघुवृत्तैस्तोत्रमेतच्चकार अहरहर नवद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्य स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायोः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् दीक्षादानन्तपस्तीर्थं योगयागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशीम् कुसुमदशननाम सर्वगन्धर्वराज शिशुशशधरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षीर्दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेता व्रजति शिवसमीपं किन्नरैस्तूयमान स्तवनमिदममोघं
पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रम् पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदाशिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः सुप्रीणितो भवति भूतपतिर्महेशः ॐ शान्तिः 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 हरिः ॐ तत्सत्